सर्वात्मानवस्थितौ शक्नो प्राकृतात्मानो न पश्यन्ति चेतसः तदादित्वं गतं तेजो जगद्भासयतेऽखिलो यच्छं गामसि यच्चाग्रो तत्तेजो विद्धि मामगौ गामाविश्वच भूतानि धारयामहमोजसा उष्णामीचौषधी सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधौ सर्वश्चाहो हृदि सन्निविष्टो मतस्पतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृतवेदविदेद चाहो द्वावैवो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि तस्थोऽक्षर उच्यते उत्तमा